मम प्रियाः देशवासिनः नमस्कारः। मन की बात इत्यस्य 98तमे उपाख्याने भवद्भिः सर्वैः साकम् आत्मानं संयोज्य प्रसीदामि तमाम्। शतकं प्रति अग्रे श्रीयमाणायाम् अस्यां यात्रायां मन की बात इत्येनं कार्यक्रमं भवन्तः सर्वे जनसहभागितायाः अभिव्यक्तेः अद्भुतमञ्चत्वेन विरचितवन्तः। प्रतिमासं लक्षशः सन्देशेषु बहूनां जनानां मन की बात इति मनोगतम् अहं प्राप्नोमि। भवन्तः स्वीय मनसः शक्तिं तु अभिजानन्त्येव, तथैव समाजस्य शक्त्या केन प्रकारेण देशस्य शक्ति संवर्धते एतत्तु वयं मन की बात इत्यस्य पृथक् पृथक् उपाख्यानेषु दृष्टवन्तः, ज्ञातवन्तः, तथा चाहम् अन्वभवं स्वीकृतवान् अपि। तद्दिनमहं स्मरामि यदा वयं मन की बात इति प्रसारणे भारतस्य पारम्परिकक्रीडानां प्रोत्साहनस्य वृत्तं चर्चितवन्तः। सत्वरमेव तदा देशे एका लहरीव समुत्पन्ना। भारतीयक्रीडाभिः संयोजनस्य, अस्यां रमणस्य एनां च अवगन्तुम्। मन की बात इति प्रसारणे यदा भारतीयक्रीडनकानां चर्चा जाता तदा देशस्य नागरिकाः एतदपि सद्यः संवर्धितवन्तः। साम्प्रतं तु भारतीयक्रीडनकानां तादृशः उन्मादः सञ्जातः यत् विदेशेष्वपि एतेषाम् अभियाचनानि अतितराम् अभिवर्धन्ते। यदा वयं मन की बात इति कार्यक्रमे स्टोरी टेलिंग इति कथाकथनस्य भारतीयविधाविषये चर्चितवन्तः तदा अस्य प्रसिद्धिरपि सुदूरं यावत् प्रसृता। जनाः अधिकाधिकं भारतीयकथाकथनस्य नानाविधाः प्रति आक्रष्टुम् आरभन्त। सखायः स्मरन्तः स्युः भवन्तः सरदार पटेल वर्यस्य जयन्त्याम् अर्थात् एकता दिवसावसरे मन की बात कार्यक्रमे वयं तिस्रीणां प्रतियोगितानां विषये चर्चितवन्तः। एताः प्रतियोगिताः देशभक्तिसम्बद्धाभिः गीत, लोरी, रङ्गवल्ली प्रतियोगिताभिः सम्बद्धाः अवर्तन्त। एतत् विज्ञापयन् अत्यन्तं प्रसन्नताम् अनुभवामि यत् देशस्य 700 जनपदेभ्यः 5 लक्षाधिकाः जनाः एतासु सोत्साहं भागं गृहीतवन्तः। आबालवृद्धैः अहमहमिकया सहभागिता कृता, अथ च 20 भाषासु प्रविष्टयः प्रेषिताः। एतासु प्रतियोगितासु सहभागं कृतवद्भ्यः सर्वेभ्यः प्रतिभागिभ्यः मम परतया अनन्ताः शुभाभिकामाः। भवत्सु प्रत्येकमपि जनः आत्मनि कश्चन नायकः एव, कलासाधकः च। भवन्तः सर्वे एतत् दर्शितवन्तः यत् स्वदेशस्य विविधतायै संस्कृत्यै च भवतां हृत्सु कियत् प्रेमा विद्यते। सखायः अद्य एतस्मिन् अवसरे भगिन्याः लता मंगेशकर वर्यायाः स्मरणं तु स्वाभाविकमिति मन्ये। यतो हि प्रतियोगिताः इमाः यदा प्रारब्धाः आसन् तदा तस्मिन्नेव दिने लता भगिनी ट्वीट सन्देशेन देशवासिनः प्रति आग्रहं कृतवती आसीत् यत् ते एतस्यां प्रथायाम् अवश्यं युक्ताः भवेयुः। सखायः लोरी इति वात्सल्यगीतिलेखन प्रतियोगितायां प्रथमं पुरस्कारं कर्णाटकस्य चामराजनगर जनपदस्य BM मंजुनाथवर्यः जितवान्। एतत् पुरस्कारं सः कन्नड भाषायां लिखितायै मलगुकन्दा इत्याख्यै वात्सल्यगीतिरचनायै प्राप्तवान्। एतत् लेखितुं प्रेरणाम् एषः स्वमात्रा पितामह्या च गीतासु लोरी गीतिकाभिः प्राप्नोत्। भवन्तः अपि एतां श्रुत्वा आनन्दिताः भविष्यन्ति। मलगु कंद मलगु कूसे मलगु नन्न जान मरिये स्वपितुः बेबी मम बुद्धिमन् प्रिय स्वपितुः गतदिवसः अन्धकारः च आगतः निद्रा देवी आगमिष्यति तारकाणाम् उद्यानात् स्वप्नान् एतां श्रुत्वा आनन्दिताः भविष्यन्ति। स्वपितुः जो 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 जो। असम राज्यस्य कामरूप जनपदस्य दिनेश गोवालावर्यः एतस्यां प्रतियोगितायां द्वितीयं पुरस्कारं जितवान्। एतेन या वात्सल्यगीतिः लिखिता तस्यां स्थानीयस्य कोहार अर्थात् मृत्तिकया धातुना च पात्र निर्मातॄणां प्रसिद्धकलायाः निदर्शनम् अस्ति। कोहार कोकाए मुनाती अनीसे मुनाती हसेनो की आर्य कुंभकारः स्यूतं स्वीकृत्य समायातः अपि स्यूते किम् अस्तीति
उद्घाट्य दृष्टः कुम्भकारस्य स्यूतः तदा स्यूते प्राप्तः आकर्षकः कंसः अस्माकं पुत्री कुम्भकारं पृष्टवती कथम् अस्ति एषः लघुकंसः। गीतैः अथ च वात्सल्यगीतिभिः इव रङ्गवल्ली प्रतियोगिता अपि अत्यन्तं लोकप्रिया अवर्तत। एतस्यां सहभागकर्तृभिः उत्तमोत्तमाः सुन्दर्याः रङ्गवल्ल्याः विरच्य प्रेषिताः। एतस्यां विजेत्री प्रवृष्टिः पञ्जाबराज्यस्य कमलकुमारवर्यस्य अजायत। एतेन नेताजी सुभाषचन्द्र बोसवर्यस्य अमर हुतात्मवीर भगतसिंहस्य च अत्यन्तं सुन्दरी रङ्गवल्ली निर्मिता। महाराष्ट्रस्य सांगली स्थानस्य सचिन नरेन्द्र अवसारीवर्याः स्वीयायां रङ्गवल्ल्यां जलियांवाला उद्यानं, तत्स्थलगतं नरसंहारम् अथ च हुतात्म उधमसिंहस्य वीरतां प्रदर्शितवान्। गोवा वास्तव्येन गुरुदत्त वान्तेकर वर्येण गान्धीवर्यस्य रङ्गवल्ली निर्मिता। तत्रैव पुदुच्चेरी प्रदेशस्य मालातिसेल्वं वर्येण अपि स्वातन्त्र्यस्य महद्योद्धृषु स्वीयम् अवदानं कृतम्। देशभक्ति गीत प्रतियोगितायाः विजेत्री टी विजयदुर्गा महोदया आन्ध्रप्रदेशस्य अस्ति। तया तेलुगु भाषायां स्वीय प्रविष्टि प्रेषिता आसीत्। सा स्वक्षेत्रीयेण प्रसिद्ध स्वातन्त्र्यवीरेण नरसिम्हारेड्डी गारुवर्येण अत्यन्तं प्रेरिता अस्ति। भवन्तः अपि शृण्वन्तु विजयदुर्गावर्यायाः प्रविष्टेः एनम् अंशम्। रेनाटी सूर्युडा वीर नरसिंहुडा भारत स्वातंत्र्य समरपु अंकुरा। रेनाडु प्रान्तस्य सूर्य हे वीर नरसिंह भारतीय स्वतन्त्रता संग्रामस्य अंकुरः त्वम् अंकुशः त्वम्। आङ्ग्लीयानां न्यायरहितं निरङ्कुशदमनकाण्डं पश्य शोणितं तव उद्वेलितम् अग्निवच्च व्यवहरति। रेनाडु प्रान्तस्य सूर्य हे वीर नरसिंह। तेलुगु भाषाया अनन्तरम् अधुना अहं किञ्चन मैथिली गीतिं श्रावयामि। एतत् दीपकवत्स महोदयेन प्रेषितम् अस्ति। तेन अपि एतस्यां प्रतियोगितायां पुरस्कारः जितः। भारत दुनियाक शान छैयो भैया हमर देश महान छै। भारतम् अस्ति विश्वस्य गरिमा भ्रातः स्वीयः देशोऽस्ति महान्। दिशात्रये तोयनिधिः उत्तरे कैलासः च बलवान्। गंगा यमुना कृष्णा कावेरी कोसि कमला च बलवत्यः स्वीयः देशोऽस्ति महान्। त्रिवार्णिके वसति प्राणः सखायः एतद्भवद्भ्यः अरोचत इति भावयामि। प्रतियोगितायाम् आगतासु एतादृशीनां प्रविष्टीनां सूची तु अत्यन्तं दीर्घा। भवन्तः संस्कृतिमन्त्रालयस्य वेबसाइट फलके एताः प्रविष्टिः स्वपरिवारेण सह पश्यन्तु शृण्वन्तु च। अनेन प्रेरिताः भविष्यन्ति भवन्तः। मम प्रियाः देशवासिनः, वार्ता यदि वाराणस्याः भवेत्, शहनायवाद्यस्य भवेत्, उस्ताद बिस्मिल्लाह खान वर्यस्य भवेत्, तर्हि स्वाभाविकमस्ति मम अवधानं तत्र भवेत् एव। कतिपयदिनेभ्यः पूर्वम् एव उस्ताद बिस्मिल्लाह खान युव पुरस्काराः प्रदत्ताः। एते पुरस्काराः संगीतस्य कला प्रदर्शनस्य च क्षेत्रे उदीयमानेभ्यः प्रतिभाशालिभ्यः कलाकारेभ्यः प्रदीयन्ते। ते कला संगीत जगतः लोकप्रियता वर्धनेन सह एव तत्समृद्धौ अपि स्वीयं योगदानं कुर्वन्ति। एतेषु ते कलाकाराः अपि समवेताः सन्ति यैः तेषु वाद्ययन्त्रेषु नवजीवनं सञ्चारितं। येषां लोकप्रियता कालानुक्रमेण अपक्षीयमाणा आसीत्। अधुना भवन्तः सर्वेपि एतं संगीतध्वनिं ध्यानेन शृण्वन्तु। अपि जानन्ति भवन्तः किम् इदं वाद्यं? सम्भवम् अस्ति वाद्यं न भवेत्। एतस्य वाद्ययन्त्रस्य नाम सुरसिंगार इति अस्ति। इमं च संगीतध्वनिं व्यरचयत् जॉयदीपः मुखर्जी। जॉयदीपवर्यः उस्ताद बिस्मिल्लाह खान पुरस्कारेण सम्मानितेषु युवसु अन्यतमः अस्ति। एतस्य वाद्यस्य संगीतध्वनीनां श्रवणं 5-6 दशकात् एव दुर्लभ प्रायः आसीत्। परं जॉयदीपः सुरसिंगारवाद्यं पुनः प्रसिद्धं कर्तुम्
अत्यन्तं परिश्रमं करोति। तेन एव प्रकारेण भगिन्याः उप्पलपूनागमणिवर्यायाः अपि प्रयासः अत्यन्तं प्रेरकः अस्ति। एषा तादृशी प्रथम महिला कलाकारा अस्ति या मैण्डोलिन् वाद्यवर्गे कर्णाटकसङ्गीताय एतं पुरस्कारं प्राप्तवती। तत्रैव सङ्ग्रामसिंह सुहास भण्डारेवर्यः वार्करी कीर्तनाय पुरस्कारं प्राप्नोत्। एतस्यां सूच्यां केवलं सङ्गीतेन सम्बद्धाः कलाकाराः एव न सन्ति। वि दुर्गादेवी महोदयया नृत्यस्य करकट्टम् इत्यस्यां प्राचीनशैल्यां यः पुरस्कारः जितः। एतस्य पुरस्कारस्य इतोपि एकेन विजेत्रा राजकुमार नायकवर्येण तेलङ्गानाप्रान्तस्य 31 जनपदेषु 1,100 दिनानि यावत् प्रवर्तितस्य पेरिनी ओडिसी इत्यस्य आयोजनं कृतम् आसीत्। अद्य जनाः एतान् पेरिनी राजकुमार नाम्ना परिचिन्वन्ति। पेरिनी नाट्यं भगवते शिवाय समर्पितं किञ्चन नृत्यं यदि काकतीय साम्राज्यकाले अत्यन्तं लोकप्रियमासीत्। एतस्य साम्राज्यस्य मूलम् अद्यतनेन तेलङ्गाना प्रान्तेन सम्बद्धम् अस्ति। अपरः एकः पुरस्कारविजेता साइखौम सूरचन्द्रसिंहवर्यः अस्ति। एषः मैतेयी पुङ्ग इति वाद्ययन्त्रनिर्माणे सिद्धहस्तः तदर्थं च प्रसिद्धः। एतस्य वाद्यस्य मणिपुरेण सम्बन्धः अस्ति। पूरन सिंहः एकः दिव्यांगः कलाकारः अस्ति यः राजुला, मलुशाही, न्यौली, हुड्का बोल, जागर प्रभृति विभिन्नान् सङ्गीतमाध्यमान् लोकप्रियान् कुर्वन् अस्ति। एतत् सम्बद्धानि बहूनि ध्वन्यङ्कनानि अपि अनेन सज्जीकृतानि सन्ति। उत्तराखण्डस्य लोकसङ्गीते स्वीयां प्रतिभां प्रदर्श्य पूरन सिंह महोदयेन अनेके पुरस्काराः अपि जिताः। समयसीमा अस्ति, तस्मात् अत्र सर्वेषां पुरस्कारभाजां नामग्रहणं कदाचित् न कुर्याम। परम् अहं विश्वसिमि यत् भवन्तः तेषां विषये अवश्यं पठिष्यन्ति। मम विश्वासः अस्ति यत् एते सर्वे कलाकाराः कलाप्रदर्शनम् इतोपि लोकप्रियं कर्तुं स्थानीयस्तरे सर्वान् प्रेरयन्ति। मम प्रियाः देशवासिनः, तीव्रगत्या प्रवर्धमाने अस्माकं देशे डिजिटल इंडिया इत्यस्य सामर्थ्यं प्रतिकोणं दृश्यते। डिजिटल इंडिया इत्यस्य शक्तिं गृहाणि यावत् प्रापणे विभिन्नानाम् एप्स् इति तन्त्रांशानां महती भूमिका भवति। एतादृशम् एव किञ्चन ऐप् इति तन्त्रांशः ई-सञ्जीवनी अस्ति। अनेन दूरभाषीय परामर्शः अर्थात् सुदूरम् उपविष्टेन चिकित्सकेन सह दृश्यश्रव्यमाध्यमेन स्वकीयस्य रोगस्य विषये परामर्शं कर्तुं शक्नुवन्ति। एतं तन्त्रांशम् उपयुज्य अधुनावधि दूरभाषीय परामर्शकर्तॄणां संख्या 10 कोट्यधिका संवृत्ता। भवन्तः कल्पनां कर्तुं प्रभवन्ति, दृश्यश्रव्यमाध्यमेन 10 कोटि संख्याकानां रोगी चिकित्सकानाम् अद्भुत सम्बन्धः अस्ति। एतत् हि महदुपलब्धिः वर्तते। एतदर्थम् अहं सर्वान् चिकित्सकान् अथ एतस्याः सुविधायाः लाभस्वीकर्तॄन् रोगिणः वर्धापयामि। भारतीयाः प्रविधिं कथं स्वजीवनस्य अंगत्वेन कृतवन्तः एतत् हि सजीवम् उदाहरणमस्ति। वयं दृष्टवन्तः यत् कोरोना काले ई-सञ्जीवनी ऐप् इति तन्त्रांशेन कल्पितः दूरभाषीय परामर्शः जनेभ्यः वरः इव सिद्धः। मदीयम् अपि मनः जातं, किमर्थं न एतस्मिन् मन की बात कार्यक्रमे केनचित् चिकित्सकेन अथ च रोगिणा सह सम्भाषयेयम् अथ भवतः सर्वान् यावत् विषयं प्रापयेयम्। वयम् एतद् ज्ञातुं यतेमहि यत् टेलीकन्सल्टेशन् इति दूरभाषीय परामर्शः जनेभ्यः कियत् प्रभावपूर्णः अवर्तत। अस्माभिः सह सिक्किम राज्यस्य चिकित्सकः मदनमणि महोदयः अस्ति। डॉक्टर मदनमणि सिक्किम वास्तव्यः एव अस्ति, परं तेन MBBS पाठ्यक्रमः धनबादतः अधीतः। अनन्तरं बनारस हिन्दू विश्वविद्यालयात् MD इति उपाधिं प्राप्तवान्। सः ग्रामक्षेत्रेषु निवसद्भ्यः शतशः जनेभ्यः दूरभाषीय परामर्शं कृतवान् अस्ति। प्रधानमन्त्रीवर्यः डॉक्टर मदनमणि महोदयः वदति खलु? डॉक्टर मदनमणिः आम्। प्रधानमन्त्रीवर्यः नमस्कारः मदनमणि महोदय। नमस्कारः श्रीमन् प्रधानमन्त्रीवर्य, अहं नरेन्द्र मोदी वदन् अस्मि। डॉक्टर मदनमणिः आम् श्रीमन्। अपि भवान् वाराणस्याम् अधीतवान्? डॉक्टर मदनमणिः आम्, अहं वाराणस्यां पठितवान्। भवदीया चिकित्सा क्षेत्रीया शिक्षा तत्रैव अभवत्? आम् आम् श्रीमन्। प्रधानमन्त्रीवर्य, यदा भवान् वाराणस्याम् आसीत् तदानन्तनी वाराणसी तु दृष्टा, परम् अद्यतनीं परिवर्तितां च वाराणसीं द्रष्टुं गतवान् न वा? डॉक्टर मदनमणिः प्रधानमन्त्रीवर्य,
यदारभ्य अहं सिक्किमं प्रत्यागतः अहं गन्तुं न शक्तवान्, परं श्रुतवान् अस्मि यत् तत्र बहु परिवर्तनं जातम्। प्रधानमन्त्रीवर्यः, कति वर्षाणि जातानि वाराणसीतः आगमनात् परं? डॉक्टर मदन मणिः, वाराणसीतः मया 2016तमे वर्षे आगतम्। प्रधानमन्त्रीवर्य, अहो, तर्हि अवश्यं गन्तव्यं तत्र भवता। आम् आम्। प्रधानमन्त्रीवर्य, अस्तु, अहं तु एतदर्थं दूरवाणीं कृतवान् यतः भवान् सिक्किमस्य अन्तर्वर्तिनः भागेषु सुदूरं पर्वतेषु च स्थित्वा तत्रत्य जनान् दूरभाषीय परामर्शान् प्रदाय महतीं सेवां कुर्वन् अस्ति। डॉक्टर मदन मणिः, आम् महोदय। प्रधानमन्त्रीवर्य, अहं मन की बात इत्यस्य श्रोतॄन् भवदनुभवान् श्रावयितुम् इच्छामि। डॉक्टर मदन मणिः, आम् महोदय। प्रधानमन्त्रीवर्यः, किञ्चित् मां विज्ञापयतु स्वीयान् अनुभवान्। डॉक्टर मदन मणिः, अनुभवाः तु उत्तमाः सन्ति प्रधानमन्त्रीवर्य। किमस्ति, सिक्किमे अत्यन्तं निकटस्थं प्राथमिकं स्वास्थ्यसेवाकेन्द्रं गन्तुम् अपि लोकैः आरुह्य याने उपविश्य 100-200 वा रूप्यकमितं धनव्ययं करणीयम् एव। अथ च तत्र प्राप्य चिकित्सकः मिलेत् न वा, एषा अपि काचित् समस्या भवति। तस्याम् अवस्थायां सुदूरस्थितैः जनैः सह वयं दूरभाषादियन्त्रे संयुज्य साक्षात् परामर्शं कुर्मः। स्वास्थ्य कल्याण केन्द्राणां ये खलु सामुदायिक स्वास्थ्याधिकारिणः भवन्ति ते जनानां सम्पर्कम् अस्माभिः कारयन्ति। वयं च लोकानां पूर्वतनं रोगं तत्सम्बद्धं परीक्षणम् अवलोक्य वर्तमानस्थितिं विज्ञापयामः। प्रधानमन्त्रीवर्यः, अर्थात् पत्रकाणि अपि प्रेषयन्ति? डॉक्टर मदन मणिः, आम्, पत्रकाणि अपि प्रेषयामः। अथ च कदाचित् परीक्षणपत्रकादि प्रेषणं न सम्भाव्यते तदा ते पठित्वा अस्मान् बोधयन्ति। प्रधानमन्त्रीवर्यः, तत्रत्य कल्याणकेन्द्रस्य चिकित्सकः बोधयति? डॉक्टर मदन मणिः, आम्, कल्याणकेन्द्रे यः CHO भवति, सामुदायिक स्वास्थ्याधिकारी इति। प्रधानमन्त्रीवर्यः, यः रोगी भवति सः स्वीयाः समस्याः भवन्तं साक्षात् सूचयति खलु? डॉक्टर मदन मणिः, आम्, आदौ रोगी समस्याः वदति, अनन्तरं पुरातनपत्राणि पश्यामः। तत्रापि यदि किञ्चित् नूतनं यदि अस्माभिः प्रष्टव्यं, यथा कस्यचित् वक्षसः परिश्रवणम् अपेक्षितं, यदि कस्यचित् पादयोः वृद्धिः अस्ति न वा, यदि सामुदायिक स्वास्थ्याधिकारी एतादृशं न पश्यति तर्हि वयं तम् एतादृश परीक्षणार्थं कथयामः। नेत्राणि द्रष्टुं, रक्तन्यूनतां ज्ञातुं, यदि कासः अस्ति तर्हि वक्षसः परिश्रवणार्थं कथयामः। प्रधानमन्त्रीवर्यः, भवतां वार्ताप्रकारः श्रव्यात्मकः भवति उत दृश्यश्रव्यमाध्यमः अपि उपयुज्यते? डॉक्टर मदन मणिः, आम्, दृश्यश्रव्यमाध्यमस्य उपयोगः सम्भाषणार्थं क्रियते। प्रधानमन्त्रीवर्य, तर्हि रोगिणं भवान् अपि पश्यति? डॉक्टर मदन मणिः, रोगिणम् अपि द्रष्टुं समर्थाः भवामः। प्रधानमन्त्रीवर्य, रोगिणः कः भावः भवति? डॉक्टर मदन मणिः, रोगी सन्तोषम् अनुभवति, यतः चिकित्सकं समीपतः पश्यति। तस्य भ्रमः भवति यत् औषधीनां मात्रा अल्पा करणीया, वर्धनीया वा, यतो हि सिक्किमे आधिक्येन रोगिणः मधुमेहस्य, उच्च रक्तचापस्य च भवन्ति। अथ च ताम् एकां मधुमेहस्य, उच्च रक्तचापस्य च औषधिं परिवर्तयितुं चिकित्सकमेलनाय कियत् दूरं गन्तव्यं भवति। परं दूरभाषीय परामर्शद्वारा चिकित्सकः अपि तत्रैव लभते। अथ च औषधिः अपि स्वास्थ्य कल्याण केन्द्रे निःशुल्कौषध प्रकल्पान्तर्गतं मिलति। तस्मात् तत एव औषधयः स्वीकृत्य गच्छति रोगी। प्रधानमन्त्री, अस्तु मदनमणि महोदय, भवान् जानाति यत् रोगिणः स्वभावः भवति यत् यावत् चिकित्सकः न आगच्छति, चिकित्सकः न पश्यति, तावदसौ सन्तुष्टः न भवति। तथैव च वैद्यः अपि अनुभवति यत् रोगी तु द्रष्टव्यः अस्ति। तत्र समग्र परामर्शः दूरसञ्चारेण एव क्रियते। तदा चिकित्सकः किम् अनुभवति, रोगी च किम् अनुभवति? डॉक्टर मदन मणिः, आम्, तत्तु वयमपि अनुभवामः यत् यदि रोगिणा मन्यते यत् चिकित्सकेन द्रष्टव्यः तर्हि यत्किमपि अस्माभिः द्रष्टव्यं भवति तद्वयं स्वास्थ्याधिकारिणा सम्भाष्य वीडियो माध्यमेन पश्यामः। कदाचिच्च वीडियो मध्ये एव रोगी समीपम् आगत्य आत्मीयानां समस्यानां प्रदर्शनं करोति। यदि कस्यचित् तत्सम्बद्धा समस्या अस्ति तदापि वीडियो माध्यमेन एव दर्शयति। एतेन तेपि जनाः सन्तोषम् अनुभवन्ति। प्रधानमन्त्री, अनन्तरं तेन उपचारेण रोगी सन्तोषम् अधिगच्छति वा?
किम् अनुभूयते? अपि रोगी स्वस्थः भवति? डॉक्टर मदनमणिः आम्, बहु सन्तोषः प्राप्यते, वयमपि सन्तोषं प्राप्नुमः महोदय, यतो हि सम्प्रति अहं स्वास्थ्य विभागे अस्मि, सहैव च दूरपरामर्शमपि करोमि, एवं सञ्चिकया सहैव रोगिणः परीक्षा मम कृते अतीव सुखदानुभवः भवति। प्रधानमन्त्री सामान्यतया भवत्सकाशं कियन्तः रोगिणः दूरपरामर्शार्थं प्राप्यन्ते? डॉक्टर मदनमणिः आसाम्प्रतं मया 37-5 रोगिणः दृष्टाः। प्रधानमन्त्री अहो, अस्यार्थः अस्ति यत् भवता अस्मिन् बहु नैपुण्यम् अधिगतम्। डॉक्टर मदनमणिः आम्, एतेन सुखम् अनुभूयते। प्रधानमन्त्री अस्तु, अहं भवद्भ्यः शुभकामनाः व्याहरामि। अस्य प्रविधेः उपयोगेन भवान् सिक्किमस्य दूरस्थेषु वनपर्वतेषु निवसतां जनानां महतीं सेवां करोति। तथा च सुखदः विषयः अस्ति यदस्माकं देशस्य दूरस्थेषु अपि क्षेत्रेषु प्रविधेः एतादृशः सदुपयोगः क्रियते। अस्तु, मम पक्षतः भवतः बहु अभिनन्दनम्। डॉक्टर मदनमणिः धन्यवादाः। सखायाः डॉक्टर मदनमणि महोदयस्य वक्तव्येन स्पष्टं भवति यत् ई-सञ्जीवनी ऐप् कथं तस्य साहाय्यं करोति। डॉक्टर मदन महाभागानन्तरं वयमधुना अन्येन मदनेन मिलामः। असौ उत्तरप्रदेशस्य चन्दौली जनपदवासी मदन मोहन लालवर्यः अस्ति। संयोगवशेन चन्दौली बनारसं निकषा एवास्ति। आगच्छन्तु, मदन मोहन वर्येण जानीमः यत् ई-सञ्जीवनी विषये रोगीरूपेण तस्य अनुभवः कीदृशः अवर्तत। प्रधानमन्त्री मदन मोहन नमो नमः। मदन मोहनः नमस्कारः। नमस्कारः महोदय। प्रधानमन्त्री नमस्कारः। अस्तु, अहं सूचितोऽस्मि यत् भवान् मधुमेह रोगी अस्ति। मदन मोहनः एवं। प्रधानमन्त्री भवान् च प्रविधेः उपयोगेन दूरपरामर्शं कृत्वा आत्मनः रोगसम्बद्धं साहाय्यं गृह्णाति। मदन मोहनः एवं। प्रधानमन्त्री अहं रोगी भावेन भवतः अनुभवान् श्रोतुमिच्छामि, यतोऽहं देशवासीनां कृते एतत् वृत्तं प्रसारयितुमिच्छामि। अद्य अस्माकं ग्रामेषु निवसन्तः जनाः अपि कथम् अद्यतनप्रविधेः उपयोगं कर्तुं शक्नुवन्ति, किञ्चित् कथयतु यत् भवान् कथं करोति। मदन मोहनः एवमस्ति महोदय, चिकित्सालयाः दूरे सन्ति। यदा च मां मधुमेहः जातः तदा 5-6 किलोमीटर् दूरं गन्तव्यं भवति स्म, दर्शयितव्यं भवति स्म। यावच्च एषा व्यवस्था भवता उपपादिता, इदानीं गच्छामः, परीक्षा भवति, अन्यत्रस्थैः चिकित्सकैः चर्चा भवति, औषधमपि दीयते। एतेन अस्माकं महान् लाभः भवति, अन्ये जनाः अपि तेन लाभं प्राप्नुवन्ति। प्रधानमन्त्री तदा प्रत्येकं समये स एव चिकित्सकः भवन्तं पश्यति अथवा वैद्याः परिवर्तिताः जायन्ते। मदन मोहनः यदा एकः चिकित्सकः न अवगच्छति तर्हि स अन्येन चिकित्सकेन चर्चां कृत्वा तेन अस्माकं वार्तालापं कारयति। प्रधानमन्त्री चिकित्सकाः यत् मार्गदर्शनं करोति तेन भवतः पूर्णलाभः भवति वा? मदन मोहनः अस्माकं लाभः भवति, तेन अस्माकं बहु लाभः अस्ति। अन्येषां ग्रामाणां जनाः अपि तेन लाभम् आप्नुवन्ति। सर्वे जनाः तत्र पृच्छन्ति यत् अस्माकं रक्तापीडः अस्ति, शर्करा अस्ति, परीक्षणं करोतु, औषधं कथयतु इति। पूर्वं च 5-6 किलोमीटर् मितं यावत् गच्छन्ति स्म। सुदीर्घा पङ्क्तिः भवति स्म, परीक्षणालये अपि पङ्क्तिः भवति स्म, प्रतिदिनं समयस्य हानिः भवति स्म। प्रधानमन्त्री अर्थात् भवतः समयः अपि रक्षितः भवति। मदन मोहन तथा धनस्यापि व्ययः भवति स्म। अत्र च सर्वाः सेवाः निःशुल्कं भवन्ति। प्रधानमन्त्री अस्तु, यदा भवतः समक्षं चिकित्सकः भवति तदा विश्वासः उत्पद्यते यद् एषः चिकित्सकः अस्ति, तेन मम नाडी परीक्षिता अस्ति, मम नेत्रं जिह्वा अपि परीक्षिता अस्ति, एतेन भिन्नः भावः उद्भवति। साम्प्रतं यदा दूरपरामर्शः क्रियते तर्हि तादृश एव सन्तोषः अनुभूयते वा? मदन मोहन आम्, सन्तोषः भवति। अहम् अनुभवामि यदसौ अस्माकं नाडीं गृह्णाति, स्यन्दनमापिनीं स्थापयति। अहं च अतीवानन्दम् अनुभवामि यद् भवता एतादृशी उत्तमव्यवस्था कृता, येन अस्माभिः कष्टेन तत्र गन्तुं भवति स्म, भाटकं दीयते स्म, तत्र पङ्क्तिषु स्थातव्यं भवति स्म। अधुना तु समस्या समाप्ता अस्ति। अस्माभिः च सर्वाः सुविधाः गृहे एव अवाप्यन्ते। प्रधानमन्त्री अस्तु मदन मोहन, मम पक्षतः भवद्भ्यः बहु शुभकामनाः। अस्मिन् वयसि अपि भवान् प्रविधिम् अधिगच्छति, उपयोगं च करोति,
अन्येभ्यः अपि कथयतु येन जनानां समयः रक्षितः भवतु, धनमपि रक्षितं स्यात्, तेषामपि किमपि मार्गदर्शनं भवतु, येन औषधादयः उत्तमरीत्या भवन्तु। मदनमोहनः एवमेव। प्रधानमंत्री अस्तु मम पक्षतः बहु शुभकामनाः मदनमोहन महोदय। बनारस नगरी भवता काशी विश्वनाथ स्थानकत्वेन विकासिता, एतेनाहं भवतः अभिनन्दनं व्याहरामि। प्रधानमंत्री अहं भवन्तं धन्यवादं ज्ञापयामि। मया किं कृतं? बनारस जनैः बनारस नगरी निर्मिता अस्ति, अन्यथा अहं तु गङ्गामातुः सेवायै गङ्गामात्रा आहूतः अस्मि, एतदेव, अन्यत् किमपि नास्ति। अस्तु, भवते बहु शुभकामनाः। नमो नमः। मदनमोहन नमस्कारः महोदय। प्रधानमंत्री नमस्कारः। सखायः ई-सञ्जीवनी ऐप् इति देशस्य सामान्यजनस्य मध्यमवर्गस्य पार्वत्यक्षेत्रेषु निवसतां जनानां च कृते जीवनरक्षकपटलत्वेन समुद्भवति। एषा एव भारतस्य अङ्कीयक्रान्तिशक्तिः अस्ति। अस्य च प्रभावं वयमद्य प्रत्येकं क्षेत्रे अनुभवामः। भारतस्य UPI इत्यस्य सामर्थ्यमपि भवन्तः जानन्ति। विश्वस्य अनेक देशाः एतं प्रति आकृष्टाः सन्ति। कतिपयदिनपूर्वं भारतस्य सिङ्गापुरस्य च मध्ये UPI पे नाउ लिंक लॉन्च संयोगः आरब्धः अस्ति। अधुना सिङ्गापुर भारतयोः जनाः तथैव चलभाषयन्त्रेण धनान्तरणं कुर्वन्ति यथा स्वदेशे कुर्वन्ति। अहं प्रसन्नः अस्मि यत् जनाः तस्य लाभं ग्रहीतुम् आरब्धवन्तः। भारतस्य ई-सञ्जीवनी ऐप् भवतु, UPI वा, एते जीवनसौमनस्यं वर्धयितुम् अतीव सहायकाः सिद्धाः जाताः सन्ति। मम प्रियाः देशवासिनः, यदा कस्मिंश्चित् देशे विलुप्यमाना कापि पक्षिप्रजातिः जीवजन्तुः वा संरक्षते तदा तस्य चर्चा अखिल जगति सञ्जायते। अस्माकं देशे एतादृश बहव्यः महत्यः परम्पराः सन्ति याः लुप्ताः अवर्तन्त, जनानां मस्तिष्कतः अपाकृताः आसन्, परमधुना जनसहभागितायाः सामर्थ्येन तेषां पुनरुत्थानाय प्रयासाः क्रियन्ते। एतस्य चर्चायै मन की बात इत्यस्मात् श्रेष्ठतरः मञ्चः किम् अपरः भविष्यति। इदानीं यदहं भवद्भ्यः सूचयामि तद् ज्ञात्वा भवन्तः यथार्थतया प्रसन्नाः भविष्यन्ति, दायं प्रति गर्वः भविष्यति। अमेरिका देशे निवसता कंचन बैनर्जी महोदयेन दाय संरक्षणेन सम्बद्धम् एतादृशमेव अभियानं प्रति ममावधानम् आकृष्टम्। अहं तस्मै अभिनन्दनं व्याहरामि। सखायः पश्चिम बंगाले हुगली जनपदस्य बांसबेरिया नगरे अस्मिन् मासे त्रिबेनी कुम्भो महोत्सव इत्यस्य आयोजनं कृतमस्ति। 8 लक्षाधिकाः भक्ताः अस्मिन् भागं गृहीतवन्तः। परम् अपि भवन्तः जानन्ति यद् एषः एतावत् विशिष्टः किमर्थमस्ति? विशेषः अस्ति यतोहि एषा प्रथा 700 वर्षाणाम् अनन्तरं पुनरुज्जीविता अभवत्। यद्यपि एषा परम्परा सहस्रवर्षपुरातना अवर्तत, परं दौर्भाग्येन 700 वर्षपूर्वं बंगालस्य त्रिबेनी क्षेत्रे आयोज्यमानः एषः महोत्सवः स्थगितः अवर्तत। स्वातन्त्र्यानन्तरं तस्य पुनरारम्भः कर्तव्यः आसीत्, परन्तु तदपि न समभवत्। वर्षद्वयपूर्वं स्थानीयजनैः त्रिबेनी कुम्भो पारिचोलोना शोमिते इत्यस्य माध्यमेन एषः महोत्सवः पुनः प्रचलितः अस्ति। अहमेतेन आयोजनेन सम्बद्धेभ्यः सर्वेभ्यः जनेभ्यः वर्धापनं व्याहरामि। भवन्तः केवलं परम्परामेव जीवितां न कुर्वन्ति, अपि तु भारतस्य सांस्कृतिकं दायमपि रक्षन्तु। सखायः पश्चिमबङ्गाले त्रिबेनी स्थलं शताब्देभ्यः पवित्रस्थानत्वेन प्रसिद्धमस्ति। अस्योल्लेखः विभिन्नेषु मङ्गलकाव्येषु, वैष्णवसाहित्ये, शाक्तसाहित्ये, अन्येषु च बाङ्ग्लासाहित्यग्रन्थेषु अपि प्राप्यते। विभिन्नैः ऐतिहासिकैः प्रपत्रैः ज्ञायते यत् कदाचिदेषः प्रदेशः संस्कृतभाषायाः, शिक्षायाः, भारतीयसंस्कृतेः च केन्द्रत्वेन स्थापितः आसीत्। अनेके साधवः एतत् क्षेत्रं माघसङ्क्रान्त्यवसरे कुम्भस्नानार्थं पवित्रस्थलं मन्यन्ते। त्रिबेनीनगरे भवन्तः अनेके गङ्गाघट्टाः, शिवालयाः, टेराकोटा निर्मिताभिः वास्तुकलाभिः अलङ्कृतानि प्राचीनभवनानि च द्रष्टुं पारयन्ति। त्रिबेनीदायस्य पुनः स्थापनार्थं कुम्भपरम्परायाश्च गौरवं पुनरुज्जीवयितुं गतवर्षे अत्र कुम्भमेलकायोजनं कृतमासीत्। 7 शताब्दस्य अन्तरेण आयोजितेन एतेन 3 दिवसीयेन कुम्भमहास्नानेन मेलकेन च अस्मिन् प्रदेशे नूतनोर्जा सञ्चारिता जाता।
दिनत्रयेषु प्रतिदिनम् आयोजितासु गंगा आरती रुद्राभिषेक यज्ञादिषु बहुसंख्यासु जनाः भागं गृहीतवन्तः। साम्प्रतम् आयोजिते महोत्सवे विविधाः आश्रमाः, मठाः, अखाडाश्च समाविष्टाः अजायन्त। बांग्ला परंपरा संबद्धाः कीर्तन, बाउल, गोडियो नृत्यो, स्त्रीखोल, पोटेरगान, छौ नाच इत्यादयः विधाः सायंकालीनेषु कार्यक्रमेषु आकर्षण विषयाः अभवन्। अस्माकं यूनां देशस्य सौवर्णेन इतिहासेन समायोजनस्य एषः अतीव प्रशंसनीयः प्रयासः अवर्तत। भारते एतादृशाः अन्याः अपि परम्पराः सन्ति येषां पुनरुत्थानस्य आवश्यकता वर्तते। अहम् आशान्वितः अस्मि यत् तेषां विषये जायमाना चर्चा जनान् अस्यां दिशि अवश्यमेव प्रेरयिष्यति। मम प्रियाः देशवासिनः, अस्माकं देशे स्वच्छ भारत अभियानेन जनसहभागितायाः भावः एव परिवर्तितः अस्ति। देशे कुत्रापि यदि स्वच्छतया सम्बद्धः किमपि भवति चेत् तर्हि जनाः तस्य विवरणं मह्यम् अवश्यं प्रेषयन्ति। एवं ममावधानं हरियाणा राज्यस्य यूनाम् एकस्मिन् स्वच्छताभियाने आकृष्टमस्ति। हरियाणा राज्यस्य एकः ग्रामः दुल्हेडी इत्यस्ति। अत्र युवभिः निर्णीतं यत् स्वच्छता विषये भिवानीनगरं प्रतीकरूपेण स्थापनीयम् अस्ति। तैः युव स्वच्छता जनसेवा समितिः इत्येषा स्थापिता। अनया समित्या सम्बद्धाः युवानः प्रातः 4 वादने भिवानीं प्राप्नुवन्ति। ते नगरस्य विभिन्नेषु स्थानेषु मिलित्वा स्वच्छताभियानं चालयन्ति। आसाम्प्रतम् एते जनाः नगरस्य विभिन्नभागेभ्यः नैकटनमितानाम् अवकराणाम् उन्मूलनं कृतवन्तः सन्ति। सखायाः वेस्ट टू वेल्थ इति अवकरतः धनार्जनम् अपि स्वच्छ भारत अभियानस्य महत्वपूर्णः पक्षः अस्ति। ओडिशा राज्यस्य केन्द्रपाड़ा जनपदस्य वास्तव्या भगिनी कमलामो हराना महाभागा एकस्य स्वयं साहाय्य समूहस्य सञ्चालनं करोति। अस्य समूहस्य महिलाः दुग्धस्यूतैः अन्यैश्च कृतकपुटादिभिः मञ्जूषाः चलभाषपिटकादयः रचयन्ति। एतत् स्वच्छतया साकं तासां वृत्त्यर्जनस्य अपि उत्तमः स्रोतः जायते। यदि वयं निश्चयं कुर्याम तर्हि स्वच्छ भारतस्य कृते प्रभूतं योगदानं कर्तुं शक्नुमः। न्यूनातिन्यूनं प्लास्टिक् पुटस्य स्थाने वस्त्रपुटं स्थापयितुं सङ्कल्पः तु अस्माभिः सर्वैः धारणीयः। भवन्तः अनुभविष्यन्ति यत् भवताम् एषः सङ्कल्पः भवतः कृते कियान् सन्तोषप्रदः अस्ति, अन्येषां च कृते उत्प्रेरकः अपि भवति। मम प्रियाः देशवासिनः, अद्य मया भवद्भिः साकं मिलित्वा पुनः अनेकेषु प्रेरणास्पदविषयेषु चर्चा विहिता। परिवारेण साकं तस्य श्रवणं विहितं। साम्प्रतं च आदिवसं तस्य मननं विधास्यामः। वयम् अस्माकं देशस्य कर्मठतायाः यावतीं चर्चां कुर्मः तावतीम् एव ऊर्जां वयम् अधिगच्छामः। एतेनैव ऊर्जाप्रवाहेण साकं चलायमानाः वयमद्य मन की बात इत्यस्य 98तमं प्रकरणं यावत् आगताः। कतिपयेभ्यः दिनेभ्यः परं होलिका उत्सवः अस्ति। भवद्भ्यः सर्वेभ्यः होलिकायाः हार्दिकाः शुभकामनाः। अस्माभिः स्वीयोत्सवाः वोकल फॉर लोकल इति संकल्पेन आमाननीयाः। स्वीयानुभवानां मया साकं सहभागीकरणं मा विस्मरन्तु। तावत् मह्यं सौप्रस्थानिकं व्याहरन्तु। आगामिनिवारं पुनः नूतन विषये सह मेलिष्यामः। बहु धन्यवादाः। नमस्कारः।